अस्य श्री संकष्टहरस्तोत्रमन्त्रस्य श्रीमहागणपतिर्देवता संकष्टहरणार्थे जपे विनियोगः। ॐ ओंकाररूपं त्र्यहमिति च परं यत्स्वरूपं तुरीयं त्रैगुण्यातीतनीलं कलयति मनसस्तेजसिन्धूरमूर्तिं योगीन्द्रैर्ब्रह्मरन्ध्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गं गं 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 गणेशं गजमुखमभितो व्यापकं चिन्तयन्ति। वं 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 विघ्नराजं भजति निजभुजे दक्षिणे न्यस्तशुण्डं क्रं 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 क्रोधमुद्रादलितरिपुबलं कल्पवृक्षस्य मूले दं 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 दन्तमेकं दधति मुनिमुखं कामधेन्वानिषेव्यं धं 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 धारयन्तं धनदमतिमयं सिद्धिबुद्धिद्वितीयम्। तुं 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 तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्ता क्लीं क्लीं क्लीङ्कारनाथं गलितमदमिलल्लोलमत्ताळिमालं ह्रीं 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 ह्रीङ्कारपिङ्गं सकलमुनिवरध्येयमुण्डं च शुण्डं श्रीं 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 श्रयन्तं निखिलनिधिकुलं नौमि हेरम्बबिम्बम्। लौं लौं लौङ्कारमाद्यं प्रणवमयमियं मन्त्रमुक्तावलीनां शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिनां ध्यानगम्यं डं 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 डामरूपं दलितभवभयं सूर्यकोटिप्रकाशं यं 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 यज्ञनाथं जपति मुनिवरा बाह्यमध्यन्तरं च हुं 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 हेमवर्णं श्रुतिगुणितगणं शूर्पकर्णं कृपालुं ध्येयं सूर्यस्य बिम्बं हरसि च विलसत् सर्पयज्ञोपवीतं स्वाहा हुं फट् नमो तैर्ठठ ठठ सहितैः पल्लवैः सेव्यमानम् मन्त्राणां सप्तकोटिप्रगुणित महिमाधारमीशं प्रपद्ये। पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं शक्कपत्रं पवित्रं तस्योर्ध्वं शुद्धरेखा वसुदलकमलं वा स्वतेजश्चतस्रं मध्ये हुङ्कारबीजं तदनु भगवतः स्वाङ्गषट्कं षडस्रे अष्टौ शक्तिश्च सिद्धिर्बहुल गणपतिर्विष्टरश्चाष्टकं च धर्माद्यष्टौ प्रसिद्धा दश दिश विदिता वाध्वज्जाल्यकपालं तस्य क्षेत्राधिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम् एवं यो भक्तियुक्तो जपति गणपतिं पुष्पधूपाक्षताद्यैः नैवेद्यैर्मोदकानां स्तुतियुतविलसद्गीतवादित्रनादैः राजानस्तस्य भृत्या इव युवतिकुलं दासवत्सर्वदास्ते लक्ष्मी सर्वाङ्गयुक्ता जयति च सदने किङ्करा सर्वलोकाः पुत्राः पुत्रः पवित्रारणभुवि विजयिद्यूतवादेऽपि वीरो यस्येषो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः। ॐ
अस्य श्रीसङ्कष्टहरस्तोत्रमन्त्रस्य श्रीमहागणपतिर्देवता सङ्कष्टहरणार्थे जपे विनियोगः। ॐ ओङ्काररूपं त्र्यहमिति च परं यत्स्वरूपं तुरीयं त्रैगुण्यातीतनीलं कलयति मनसस्तेजसिन्धूरमूर्तिं योगीन्द्रैर्ब्रह्मरन्ध्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गं गं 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 गणेशं गजमुखमभितो व्यापकं चिन्तयन्ति। वं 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 विघ्नराजं भजति निजभुजे दक्षिणे न्यस्तशुण्डं क्रं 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 क्रोधमुद्रादलितरिपुबलं कल्पवृक्षस्य मूले दं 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 दन्तमेकं दधति मुनिमुखं कामधेन्वानिषेव्यं धं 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 धारयन्तं धनदमतिमयं सिद्धिबुद्धिद्वितीयम्। तुं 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 तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्ता क्लीं क्लीं क्लीङ्कारनाथं गलितमदमिलल्लोलमत्ताळिमालं ह्रीं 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 ह्रीङ्कारपिङ्गं सकलमुनिवरध्येयमुण्डं च शुण्डं श्रीं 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 श्रयन्तं निखिलनिधिकुलं नौमि हेरम्बबिम्बम्। लौं लौं लौङ्कारमाद्यं प्रणवमयमियं मन्त्रमुक्तावलीनां शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिनां ध्यानगम्यं डं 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 डामरूपं दलितभवभयं सूर्यकोटिप्रकाशं यं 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 यज्ञनाथं जपति मुनिवरा बाह्यमध्यन्तरञ्च हुं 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 हेमवर्णं श्रुतिगुणितगणं शूर्पकर्णं कृपालुं ध्येयं सूर्यस्य बिम्बं हरसि च विलसत्सर्पयज्ञोपवीतं स्वाहा हुं फट् नमो तैर्ठठ ठठ सहितैः पल्लवैः सेव्यमानं मन्त्राणां सप्तकोटिप्रगुणित महिमाधारमीशं प्रपद्ये। पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं शक्कपत्रं पवित्रं तस्योर्ध्वं शुद्धरेखा वसुदलकमलं वा स्वतेजश्च तस्रं मध्ये हुङ्कारबीजं तदनु भगवतः स्वाङ्गषट्कं षडस्रे अष्टौ शक्तिश्च सिद्धिर्बहुल गणपतिर्विष्टरश्चाष्टकं च धर्माद्यष्टौ प्रसिद्धा दश दिश विदिता वाध्वज्जाल्यकपालं तस्य क्षेत्राधिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम् एवं यो भक्तियुक्तो जपति गणपतिं पुष्पधूपाक्षताद्यैः नैवेद्यैर्मोदकानां स्तुतियुतविलसद्गीतवादित्रनादैः राजानस्तस्य भृत्या इव युवतिकुलं दासवत्सर्वदास्ते लक्ष्मी सर्वाङ्गयुक्ता जयति च सदने किङ्करा सर्वलोकाः पुत्राः पुत्रः पवित्रारणभुवि विजयिद्यूतवादेऽपि वीरो यस्येषो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः। ॐ
अस्य श्रीसङ्कष्टहरस्तोत्रमन्त्रस्य श्रीमहागणपतिर्देवता सङ्कष्टहरणार्थे जपे विनियोगः। ॐ ओङ्काररूपं त्र्यहमिति च परं यत्स्वरूपं तुरीयं त्रैगुण्यातीतनीलं कलयति मनसस्तेजसिन्धूरमूर्तिं योगीन्द्रैर्ब्रह्मरन्ध्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गं गं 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 गणेशं गजमुखमभितो व्यापकं चिन्तयन्ति। वं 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 विघ्नराजं भजति निजभुजे दक्षिणे न्यस्तशुण्डं क्रं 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 क्रोधमुद्रादलितरिपुबलं कल्पवृक्षस्य मूले दं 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 दन्तमेकं दधति मुनिमुखं कामधेन्वानिषेव्यं धं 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 धारयन्तं धनदमतिमयं सिद्धिबुद्धिद्वितीयम्। तुं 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 तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्ता क्लीं क्लीं क्लीङ्कारनाथं गलितमदमिलल्लोलमत्ताळिमालं ह्रीं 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 ह्रीङ्कारपिङ्गं सकलमुनिवरध्येयमुण्डं च शुण्डं श्रीं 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 श्रयन्तं निखिलनिधिकुलं नौमि हेरम्बबिम्बम्। लौं लौं लौङ्कारमाद्यं प्रणवमयमियं मन्त्रमुक्तावलीनां शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिनां ध्यानगम्यं डं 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 डामरूपं दलितभवभयं सूर्यकोटिप्रकाशं यं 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 यज्ञनाथं जपति मुनिवरा बाह्यमध्यन्तरञ्च हुं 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 हेमवर्णं श्रुतिगुणितगणं शूर्पकर्णं कृपालुं ध्येयं सूर्यस्य बिम्बं हरसि च विलसत्सर्पयज्ञोपवीतं स्वाहा हुं फट् नमो तैर्ठठ ठठ सहितैः पल्लवैः सेव्यमानं मन्त्राणां सप्तकोटिप्रगुणित महिमाधारमीशं प्रपद्ये। पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं शक्कपत्रं पवित्रं तस्योर्ध्वं शुद्धरेखा वसुदलकमलं वास्वतेजश्च तस्रम् मध्ये हुङ्कारबीजं तदनु भगवतः स्वाङ्गषट्कं षडस्रे अष्टौ शक्तिश्च सिद्धिर्बहुल गणपतिर्विष्टरश्चाष्टकं च धर्माद्यष्टौ प्रसिद्धा दश दिश विदिता वाध्वज्जाल्यकपालं तस्य क्षेत्राधिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम् एवं यो भक्तियुक्तो जपति गणपतिं पुष्पधूपाक्षताद्यैः नैवेद्यैर्मोदकानां स्तुतियुतविलसद्गीतवादित्रनादैः राजानस्तस्य भृत्या इव युवतिकुलं दासवत्सर्वदास्ते लक्ष्मी सर्वाङ्गयुक्ता जयति च सदने किङ्करा सर्वलोकाः पुत्राः पुत्रः पवित्रारणभुवि विजयिद्यूतवादेऽपि वीरो यस्येषो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः। ॐ
अस्य श्रीसङ्कष्टहरस्तोत्रमन्त्रस्य श्रीमहागणपतिर्देवता सङ्कष्टहरणार्थे जपे विनियोगः। ॐ ओङ्काररूपं त्र्यहमिति च परं यत्स्वरूपं तुरीयं त्रैगुण्यातीतनीलं कलयति मनसस्तेजसिन्धूरमूर्तिं योगीन्द्रैर्ब्रह्मरन्ध्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गं गं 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 गणेशं गजमुखमभितो व्यापकं चिन्तयन्ति। वं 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 विघ्नराजं भजति निजभुजे दक्षिणे न्यस्तशुण्डं क्रं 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 क्रोधमुद्रादलितरिपुबलं कल्पवृक्षस्य मूले दं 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 दन्तमेकं दधति मुनिमुखं कामधेन्वानिषेव्यं धं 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 धारयन्तं धनदमतिमयं सिद्धिबुद्धिद्वितीयम्। तुं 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 तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्ता क्लीं क्लीं क्लीङ्कारनाथं गलितमदमिलल्लोलमत्ताळिमालं ह्रीं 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 ह्रीङ्कारपिङ्गं सकलमुनिवरध्येयमुण्डं च शुण्डं श्रीं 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 श्रयन्तं निखिलनिधिकुलं नौमि हेरम्बबिम्बम्। लौं लौं लौङ्कारमाद्यं प्रणवमयमियं मन्त्रमुक्तावलीनां शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिनां ध्यानगम्यं डं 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 डामरूपं दलितभवभयं सूर्यकोटिप्रकाशं यं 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 यज्ञनाथं जपति मुनिवरा बाह्यमध्यन्तरं च हुं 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 हेमवर्णं श्रुतिगुणितगणं शूर्पकर्णं कृपालुं ध्येयं सूर्यस्य बिम्बं हरसि च विलसत्सर्पयज्ञोपवीतं स्वाहा हुं फट् नमो तैर्ठठ ठठ सहितैः पल्लवैः सेव्यमानं मन्त्राणां सप्तकोटिप्रगुणित महिमाधारमीशं प्रपद्ये। पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं शक्कपत्रं पवित्रं तस्योर्ध्वं शुद्धरेखा वसुदलकमलं वा स्वतेजश्चतस्रं मध्ये हुङ्कारबीजं तदनु भगवतः स्वाङ्गषट्कं षडस्रे अष्टौ शक्तिश्च सिद्धिर्बहुल गणपतिर्विष्टरश्चाष्टकं च धर्माद्यष्टौ प्रसिद्धा दश दिश विदिता वाध्वज्जाल्यकपालं तस्य क्षेत्राधिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम् एवं यो भक्तियुक्तो जपति गणपतिं पुष्पधूपाक्षताद्यैः नैवेद्यैर्मोदकानां स्तुतियुतविलसद्गीतवादित्रनादैः राजानस्तस्य भृत्या इव युवतिकुलं दासवत्सर्वदास्ते लक्ष्मी सर्वाङ्गयुक्ता जयति च सदने किङ्करा सर्वलोकाः पुत्राः पुत्रः पवित्रारणभुवि विजयिद्यूतवादेऽपि वीरो यस्येषो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः इति संकष्टहर गणेशाष्टकस्तोत्रं सम्पूर्णम्।